एकादश स्कन्धः अथ षष्ठोऽध्यायः फ्रम् श्लोका 21। ब्रह्मोवाच भूमेर्भारावताराय पुरा विज्ञापितः प्रभो त्वम् अस्माभिः अशेषात्पन्न तत्तथैवोपपादितम् धर्मश्च स्थापितः सत्सु सत्यसन्धेषु वै त्वया कीर्तिश्च दिक्षु विक्षिप्ता सर्वलोकमलापहा अवतीर्य यदोर्वंशे बिभ्रद्रूपमनुत्तमम् कर्माणि उद्धाम वृत्तानि हिताय जगतो कृताः यानि ते चरितानीश मनुष्या साधव किलौ कलौ शृण्वन्तः कीर्तयन्तश्च तरिष्यत्यञ्च सात्तमः यदुवंशेऽवतीर्णस्य भवतः पुरुषोत्तम शरच्छतं व्यतीयाय पञ्चविंशाधिकं प्रभो नादुना ते अखिलाधार देव कार्यावशेषितम् कुलं च विप्रशापेन नष्टप्रायम् अभूदिदम् ततस्वधाम परमं विशस्व यदि मन्यसे
लोकालोकपाला नः पाहि वैकुण्ठकिङ्करान् श्रीभगवानुवाच अवधारितमेतन्मे यदात विबुधेश्वर कृतं वः कार्यमखिलं भूमेर्भारोऽवतारितः तदिदं यादवकुलं वीर्यशौर्यश्रियोद्धतम् लोकं जिगृक्षद्रुद्धं मे वेलयेव महार्णवः यद्यसंहृत्य तृप्तानां यदूनां विपुलं कुलम् दन्तास्प्यनेन लोकोऽयम् उद्वेलेन विनङ्क्ष्यति इदानीं नाश आरब्धः कुलस्य द्विजशापतः यास्यामि भवनं ब्रह्मन् एतदन्ते तव नघ श्रीशुक उवाच इत्युक्तो लोकनाथेन स्वयंभू प्रणिपत्यतम् सह देवगणैर्देवः स्वधाम समपद्यत श्रीशुक उवाच इत्युक्तो लोकनाथेन स्वयंभू प्रणिपत्यतम् सह देवगणैर्देवः स्वधाम समपद्यत अत तस्या महोत्पातान् द्वारवत्यां समुत्थितान् विलोक्य भगवानाह यदुवृद्धान् समागतान् अथ तस्यां महात्मानां द्वारवत्यां समुत्थितान् श्री
श्रीभगवानुवाच एतैवै सुमहोत्पाता व्युत्तिष्ठन्तीह सर्वतः शापश्च न कुलस्यासीद् ब्राह्मणेभ्यो दुरत्ययः न वस्तव्यम् इहास्माभिः जिजीविषुभिरार्यकाः प्रभासं सुमहत्पुण्यं यास्यामोऽध्यैवमाचिरम् यत्र स्नात्वा दक्षशापात् गृहीतो यक्ष्मणोऽडुराट् विमुक्तः किल्बिषात् सद्यो बेजे भूयः कलोदयम् वयं च तस्मिन्नाप्लुत्य तर्पयित्वा पितॄन् सुरान् भोजयित्वोषिजो विप्राणानागुणवदन्धसा तेषु दानानि पात्रेषु श्रद्धयोक्त्वा महान्ति च महान्ति वै वृजिनानि तरिष्यामो दानैर्नौभिरिवार्णवम् श्रीशुक उवाच एवं भगवतादिष्टा यादवाकुलनन्दन गन्तुं कृतधियस्तीर्थं स्यन्दनान् समयुयुजन् श्रीशुक उवाच एवं भगवतादिष्टा यादवाकुलनन्दन तन्निरीक्ष्या उद्धवो राजन् श्रुत्वा भगवतोदितम्
दृष्ट्वारिष्टानि घोराणि नित्यं कृष्णमनुव्रतः विविक्त उपसंगम्य जगतामीश्वरेश्वरम् प्रणम्य शिरसा पादौ प्राञ्जलिः तं प्राञ्जलिस्तम् अभाषत उद्धव उवाच देवदेवेश योगेश पुण्यश्रवण कीर्तना संहृत्यैतत्कुलं नूनं लोकं संत्यक्ष्यते भवान् विप्रशापं समर्थोऽपि प्रत्यहन्न यदीश्वरः नाहं तवाङ्घ्रिकमलं क्षणार्धमपि केशव त्यक्तुं समुत्सहेनाथ स्वधामनय मामपि तव विक्रीडितं कृष्णार्णा परममङ्गलम् कर्णपीयूषमास्वाद्य त्यजत्यन्यस्पृहां जनः शय्यासनाटनस्तानक्रीडासनादिषु कथं त्वां प्रियमात्मानं वयं भक्तास्त्यजेमहि त्वयोपभुक्तस्रगन्धवासोऽलङ्कारचर्चिताः उच्छिष्टभोजिनो दासास्तव मायां जयेमहि वातर्शनाय ऋषयः श्रमणा ऊर्ध्वमन्तिना
वादरसनाय ऋषयः श्रवणाः ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्ता सन्न्यासिनो बलाः ब्रह्माख्यं धाम ते यान्ति शान्ता सन्न्यासिनो बलाः ब्रह्माख्यं धाम ते यान्ति शान्ता सन्न्यासिनो बलाः वादरसनाय ऋषयः श्रवणाः ऊर्ध्वमन्थिनः ब्रह्माख्यं धाम ते यान्ति शान्ता सन्न्यासिनो बलाः वयं तिह महायोगिन् भ्रमन्तः कर्मवर्त्मसु वद्वार्तया धरिष्यामः तावकै दुस्तरं तमः वयं तिह महायोगिनमन्तकर्मवर्त्मसु परन्तः कीर्तयन्तस्ते कृतानि गतितानि च गत्युत्स्मिते क्षणश्वेली यन्त्रिलोक विडम्बनम् श्रीशुक उवाच एवं विज्ञापितो राजन् भगवान् देवकीसुतः एकान्तिनं प्रियं भृत्यम् उद्धवं समभाषत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 6ष्ठोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 11 स्कन्धे 6ष्ठोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 11 स्कन्धे 6ष्ठोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं